हरिः ओम्। ॐ यं मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारम्भां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्परां। परम सम्माननीयाः व्यासश्री परिवारस्य सदस्याः अस्माकं गुरुपादाः भगवद्विधानां विदुषां साहाय्येन अद्य व्यासश्री परिवारस्य ज्ञानगंगा यात्रा प्रचलिता अस्ति। तत्र संस्कृत वाङ्मयस्य यानि क्लिष्टानि तत्त्वानि सन्ति तेषां तत्त्वानां पर्यालोचनं समाप्य इदानीं तु वस्तुतः रसतत्त्वस्य ये आधायकाः भवन्ति महान्तः कवयः अर्वाचीनाः कवयः तेषां कवीनाम् उपरि इदानीं चर्चा प्रचलिता अस्ति। अस्मिन् क्रमे अद्य तु अर्वाचीन संस्कृत साहित्यस्य सम्राट् इति कथनेन न काचित् त्रुटिः स्यात् वा कदाचित् अस्माकं अरुचिः न स्यात्। यतोहि प्रायशः वयं सर्वे जानीमः यत् भाति में भारतम् इति पद्यकाव्यं वर्तते। देशात्मोदकं काव्यं यस्य रचयितारः भवन्ति दिवंगताः रमाकान्त शुक्लवर्याः पद्मश्री रमाकान्त शुक्लवर्याः। तेषां कृतिषु गवेषणाधारा अद्य अस्माकं पुरस्तात् उपस्थापयितुं समागताः सन्ति एकनारायण पौडेल महोदयाः। इमे अपि वैदिकाः वैदिकगणस्य दिल्ली वैदिकगणस्य अध्यक्षाः सन्ति। तेषां तु महती रुचि रमाकान्त शुक्लवर्याणां कृतिषु। एतदर्थम् अस्माभिः स्वतन्त्रतया ते अनुरुद्धाः सन्ति यत् रमाकान्त शुक्लमहोदयानां कृतिषु गवेषणाधारा इति विषयमुदरीकृत्य तेषां यत् वचनामृतं तत् अस्मभ्यं प्रयच्छन्तु इति। अस्तु, अद्य वयं सर्वे सौभाग्यान्विताः यत् 2024 इति वर्षस्य प्रथमं व्याख्यानं भवति विश्वप्रसिद्ध कवीनां रमाकान्त शुक्लवर्याणाम् उपरि। अहम् अनुरुन्धे वयं सर्वे मिलित्वा एतत् कार्यम् अग्रे सारयामः। अद्य अस्माभिः सह संयुक्ताः सन्ति अस्माकं सर्वेषां गुरवः महान्तः कवयः स्मितास्याः शारदातनयाः आचार्यः प्रोफेसर प्रमोद चंद्र मिश्रवर्याः। तेषां दर्शनेन झटित्येव स्वयं सरस्वती संस्कृत सरस्वती आगच्छति। संयोजकत्वेन उपस्थिताः सन्ति वरिष्ठाः शाब्दिकाः काव्ये दत्तप्राणाः वेद वेदान्तादि शास्त्रेष्वपि दक्षाः अस्माकं कनिष्ठ भ्रातृवर्याः डीन महोदयाः प्रशांत कुमार महला महोदयाः रायगंज विश्वविद्यालयस्य। अस्माकं निर्देशकाः उमाकान्त पण्डावर्याः सन्ति। शृङ्गेरीतः अस्माभिः सह सम्मिलिताः सन्ति आचार्य दुर्गाशरण रथ महोदयाः। दिल्लीतः विश्वनाथ महता महोदयाः। अन्येपि बहवः विद्वांसः गतिकृष्ण महोदयाः झारखण्डतः सन्ति। अन्ये अपि आगच्छन्ति। सत्पति महोदयाः अपि आगमिष्यन्ति। इदानीं तु अहम् अनुरुन्धे वैदिक मंगलाचरण पुरस्सरमेव प्रशांत कुमार महला महोदय कार्यक्रमम् अग्रे सारयन्तु। अद्य एकं सुन्दरं तत्त्वम् अस्माकं पुरस्तात् नारायण पौडेल महोदयाः उपस्थापयिष्यन्ति। आचार्य पद्मश्री रमाकान्त शुक्लवर्याणां कृतिषु गवेषणाधारा। इदानीम् अहम् अनुरुन्धे दुर्गाशरण रथ महोदयाः वैदिक मंगलाचरणं कुर्वन्तु। तदनन्तरं प्रशांत कुमार महला महोदय एव सञ्चितनं कुर्वन्तु। दुर्गाशरण। श्री गुरुभ्यो नमः। हरिः ओम्। यशवानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्नासुव धातारातिः सविते दञ्जूषन्तां प्रजापतिर्निधिपादेवो अग्निः त्वष्टा विष्णुः प्रजया सद्गोरराणो यजमानाय द्रवीणं दधातु प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः।
यमनं बृहस्पतिमिन्द्रन्दानाय चोदया उवाचं विष्णु सरस्वती सवितारं च वाजिनम् हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अभिमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः वाग्मिनः भारतमातुः योग्यपुत्रेषु अन्यतमाः अस्माकम् आचार्याः हरेकृष्ण सत्पथि महोदयाः ये इदानीम् अस्माभिः सह संयोजिताः न सन्ति, झटित्येव आगमिष्यन्ति। तेषां चरणकमलयोः आदौ व्यासश्री परिवार पक्षतः अहं नतिततिः विनिवेदयामि, तेषाम् अभिवन्दनं करोमि। भवन्तः जानन्ति अस्माकं सभापतयः न केवलं साहित्यशास्त्रे सर्वेषु शास्त्रेषु कृतभूरि परिश्रमाः सन्ति। तत्र भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः प्रातस्मरणीयाः अस्माकम् आचार्याः झटित्येव अत्र आगमिष्यन्ति इति हेतुः तेषां व्यासश्री परिवार पक्षतः आदौ अहं स्वागतं करोमि। पुनश्च महत् सौभाग्यं यथा भवन्तः श्रुतवन्तः अस्माभिः सह जे अपरे अस्माकम् आचार्याः संयोजिताः सन्ति ते साक्षात् सरस्वती वरपुत्राः भवन्ति। तेषां मुखारविन्दात् यत्किमपि निर्गच्छति तत् सर्वं कविता रूपम् आदधाति इति हेतोः ते न केवलं साहित्यशास्त्रे अपि तु योगविदः भवन्ति, बहुषु शास्त्रेषु तलस्पर्शिणः विद्वांसः भवन्ति। अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ते भवन्ति कविकोकिलाः। कविता स्वतः एव तस्मात् तेभ्यो मुखारविन्दात् निर्गच्छति इति हेतोः तेषां चरणकमलयोः अहं प्रणतिततिः विनिवेदयामि। अपि च व्यासश्री परिवार पक्षतः तेषाम् आदौ अहं स्वागतं करोमि, अभिनन्दनं करोमि। अत्र यथा भवन्तः श्रुतवन्तः अस्माकं कार्यक्रमस्य प्रारम्भे दुर्गाशरणरथ महोदयः मम कनिष्ठ भ्रातृकल्पाः ते मंगलाचरणं कुर्वन्ति, वैदिकमन्त्रम् उच्चारयन्ति। अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं ते अपि धन्यवादार्हः। तेषामपि अहं व्यासश्री परिवार पक्षतः स्वागतं करोमि। येषां प्रचेष्टया अयं कार्यक्रमः प्रचलति ते भवन्ति अस्माकं समन्वयकाः बुद्धेश्वर षडङ्गिनः। ते छात्राणां कृते दत्तप्राणाः, छात्रवत्सलाः। कथं छात्राणाम् उपकारः भविष्यति, के कुत्र संस्कृतविदः सन्ति, कस्मिन् विषये कार्यं कुर्वन्ति, अस्मिन् विषये ते सर्वं विचिन्त्य प्रतिरविवासरं तान् आहूय छात्राणाम् उपकारं साधयन्ति इति हेतोः ते अपि अत्र स्वागतयोग्याः, धन्यवादार्हः इति हेतोः व्यासश्री परिवार पक्षतः अहं तेषाम् अभिवन्दनं करोमि, स्वागतं च विदधामि। अत्र अद्य अस्माकं ये भवन्ति आधारपुरुषाः ते यद्यपि साक्षात् इदानीं छात्राः भवन्ति, माने छात्रत्वेन अध्ययनं कुर्वन्ति, परन्तु तेषां प्रतिभा अतुलनीया वर्तते इति हेतोः वयं तान् छात्र आधारपुरुषान् अद्य आमन्त्रणं कृतवन्तः। ते भवन्ति एकनारायण पौडेल महोदयाः, वैदिक गणस्य दिल्ली प्रान्तस्य इमे भवन्ति अध्यक्षाः। पुनश्च इदानीं ते तत्र लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयात् इमे नव्यशास्त्र विषये स्नातकः भवन्ति इमे। पुनश्च दिल्ली विश्वविद्यालयतः स्नातकोत्तरम् उपाधिम् इमे प्राप्तवन्तः। शिक्षाशास्त्री विभागीयः छात्राः इदानीं सन्ति। पुनश्च येषां वैशिष्ट्यं भवति, येषां गुरवः ये भवन्ति प्रसिद्धाः व्याख्याकाराः गोविन्दाचार्याः भवन्ति इति हेतोः
येषां गुरवः महान्तः गुरवः सन्ति इति हेतोः गुरूणां परिचयः एव येषां परिचयः इति हेतोः येषां विषये अधिकं न वच्मि। भारत मंजूषा संस्कृत काव्यम् अपि इमे लिखितवन्तः। श्रीराम हिम काव्यम्, श्रीराम महिम काव्यम् इदानीं प्रकाशनाधीनं वर्तते। अस्य काव्यस्य सम्पादकत्वेन इमे कार्यं कृतवन्तः। अतः एकनारायण पौडेल महोदयानाम् अत्र कार्यक्रमे अहं स्वागतं करोमि व्यासश्री परिवार पक्षतः। तेषाम् अद्य आलोच्य विषयः वर्तते पद्मश्री रमाकान्त शुक्ल विरचित काव्येषु गवेषणाधारा। यथा भवन्तः श्रुतवन्तः अस्माकं समन्वयकाः उक्तवन्तः भाति मे भारतं ये भवन्ति रचयितारः तेषां बह्व्यः कृतयः सन्ति। तस्मिन् विषये अद्य अस्माकम् आलोचना भविष्यति, वयं सर्वे शृण्मः। इति हेतोः अस्माकम् आधारपुरुषाणां व्यासश्री परिवार पक्षतः पुनः एकवारं स्वागतम् अभिवन्दनं करोमि। पुनश्च अत्र बहवः विद्वांसः, बहवः गवेषकाः, शोधछात्राः सन्ति। तेषामपि आनुष्ठानिकरूपेण अस्माकम् आचार्याः प्रमोद चंद्र मिश्र महोदयाः स्वागतं करिष्यन्ति। अपि च अस्य कार्यक्रमस्य प्रस्तावनां ते उपस्थापयिष्यन्ति। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यवर्यान् प्रमोद चंद्र मिश्र महोदयान् आनुष्ठानिकरूपेण अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्तु इति। आचार्याः। चतुर्मुख मुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परम वन्दनीयाः व्यासश्री परिवारस्य अध्यक्ष महोदयाः, अस्माकं सर्वेषाम् आदरणीयाः आचार्याः, विश्वविख्याताः संस्कृत विद्वांसः हरे कृष्ण शतपथी महोदयाः, येषां समागमनं भवति इति श्रुत्वा अनेके विद्वांसः सानन्दम् अत्र संयुक्ताः भवन्ति। एतदस्माकं महत् सौभाग्यम्। एवं भूताः तलस्पर्शिनः विद्वांसः अस्माभिः सह सन्ति। न केवलं सन्ति, अपितु प्रति सप्ताहं प्रति रविवासरम् अस्मान् प्रचोदयन्ति। संस्कृतस्य परमवन्दनीयाः इमे विश्वविख्याताः विद्वांसः अस्माकम् अस्य कार्यस्य अध्यक्षवर्याः वन्दनीयाः आचार्याः कुलपतिचराः, तेषाम् आदौ अहं प्रणामाञ्जलिपूर्वकं स्वागतं कुर्वे। नाम्ना हरे कृष्णतया प्रसिद्धा जे विश्ववन्द्या विबुधाग्रगण्या सुस्वागतं स्वागतमत्र तेषां वर्षे नवीने सदसि हनव्ये। नवीन संवत्सरस्य अद्य प्रथमा सभा। षण्णवतितमं व्याख्यानम् इदं व्यासश्री ज्ञानपीठस्य। अत्र नवीने संवत्सरे अस्माभिः सह प्रमुखतया ये विराजन्ते अस्माकं वन्दनीयाः आचार्याः हरे कृष्ण शतपथी महोदयाः, आदौ वयं तेषां स्वागतं कुर्मः। व्यासश्री पीठस्य अपूर्वायं धारा, यतो वयं पश्यामः प्रति रविवासरं नवीनः कार्यक्रमः। समग्रे भारतवर्षे वयं पश्यामः अपूर्वा स्फूर्तिः। कारणं भवति तत्र श्रीराम मंदिर निर्माणं समग्र भारतवर्षस्य अत्याकर्षकः विषयः। अत्र उत्कलराज्ये भगवतः श्री जगन्नाथस्य श्रीमन्दिरं परितः परिक्रमण मार्ग निर्माणं।
एवं भूत विश्व प्रसिद्ध कार्यक्रम यस्मिन् संवत्सरे संपद्यते तस्मिन्नेव संवत्सरे चतुर्विंशत्यधिक 200तमे वर्षे अस्माकम् इयं प्रथमा सभा। अत्रापि तादृशः कश्चित् अपूर्वः विषयः संयुक्तः अस्ति। यदेव अस्माभिः ज्ञातं पद्मश्री रमाकान्त शुक्ल विरचित काव्येषु गवेषणाधारा केन जानन्ति भाति मे भारतम्। भाति मे भारतम् इति पद्यं यदा तैः पठ्यते तासु अनेकासु सभासु अयं जनः उपस्थितः आसीत्। सभा किं नृत्यति तादृशी स्थितिः आगच्छति स्म सर्वदा। एवं भूतानां विद्वद्वराणां ग्रन्थानां व्याख्यानं अद्य भविष्यति। एतदर्थं महान् हर्ष प्रकर्षः सर्वेषां हृदय कंदरे समुदेति। अत्र जे आधार पुरुष रूपेण सन्ति एको नारायण पौडेल महोदयाः वेदविदः सुकवयः तेषां कार्यक्रमस्य प्रारम्भे वयं स्वागतं कुर्मः। एको नारायण श्रीमान् पौडेलो वेदवित् कविः तस्य सुस्वागतं कुर्वे सभारम्भे सुमेधसः। पुनः वयं पश्यामः रायगंज विश्वविद्यालयस्य आचार्य प्रशांत कुमार महला महोदयाः अस्माभिः सह सन्ति जे सर्वेषु कार्यक्रमेषु शान्तधिया अस्मान् संयोजयन्ति अस्मिन् कार्यक्रमे। अतः तेषां समुपस्थित्या एव प्रशान्ता भवति सभा। आचार्य श्री प्रशान्ताख्य कुमारो महलान्वितः संयोजक वरस्यास्य स्वागतं दिव्य संसदि। दिव्य संसदि वयं तस्य तेषां स्वागतं कुर्मः। दिव्य भाषायाः इयं संसत्। अतः एवं भूता सभा कथं जायते? वयं स्वगृहे उपविश्य संस्कृत भाषा मन्दाकिन्यां स्नानं कुर्मः। एतस्य मूलं भवन्ति बुद्धेश्वर षडङ्गिनः। दिवारात्रं जे केवलं चिन्तयन्ति कथं संस्कृत धारा निर्बाधतया प्रवहिष्यति। न केवलं एतत् अपितु स्वयं समागत्य समन्वयनं कुर्वन्ति। अतः समन्वयकवर्ज्याणां बुद्धेश्वर षडङ्गिनां स्वागतं स्वागतं कुर्वे वर्षारम्भे सचेतसाम्। वर्षस्य प्रारम्भः भवति प्रथमा सभा। अत्र सचेतसाः सन्ति। सदसि अनेके विद्वांसः समवेताः सन्ति। परन्तु प्रथमं कस्य स्वरं वयं शृणुमः? श्री दुर्गा शरणाख्यानां रथानां वेदधीमतां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। व्यासश्री ज्ञानमण्डपे तेषां वैदिकानां वयं स्वागतं कुर्मः। तेषां कंठस्वरः अस्माभिः प्रति रविवासरं श्रूयते। किन्तु एवं भूता सभा मनोहरा अस्ति। तत्र कारणं किं? कारणं भवति महान्तः विद्वांसः गवेषकाः छात्राः संस्कृतप्रियाः प्रेमिणः विद्वांसः अत्र अनेके संगताः सन्ति। जेषाम् आदौ वयं स्वागतं कुर्मः। सदसि विबुधवन्द्या संगता जे बुधौघा नवसदसि नवीने वत्सरे जे समेता सुरगिरि निरतानां स्नेह भावान्वितानां सरल हृदय बाजा भाजां स्वागतं न समेषां। समेषां कृते वयं स्वागतं कुर्मः। जयतु भारतं जयतु संस्कृतम्। वयं धन्याः कृतकृत्याः आचार्याः भवतां इयं कविता माध्यमेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतवचनम् अस्माकम् अनुसरणीयमेव।
भवन्तः सर्वे श्रुतवन्तः अस्माकम् आचार्याः कथं कविता व्याजेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कृतवन्तः। मया उक्तं तेषां कंठे स्वयं सरस्वती एव निवसति इति हेतुः वयं तु धन्याः एतादृशः गुरवः अस्माभिः सह सदैव संयोजिताः भवन्ति इति हेतुः व्यासश्री परिवारपक्षतः तेषां चरणकमले पुनः एकवारं नतिततिः विनिवेदयामि। पुनश्च अपरे अस्माकं ये भवन्ति सभापतयः भवन्तः सर्वे जानन्ति ते भवन्ति प्रातस्मरणीयाः आचार्याः हरेकृष्ण सत्पथी महोदयाः। ते इदानीम् अस्य कार्यक्रमस्य अभिलक्ष्यं रहस्यम् अत्र उपस्थापयिष्यन्ति, अपि च अस्माकं समेषां कृते ते आशीर्वचनं दास्यन्ति। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् हरेकृष्ण सत्पथी महोदयान् भवन्तः कृपया अस्माकं कृते आशीर्वचनं प्रयच्छन्तु। कथयन्तु आचार्यः, कथयन्तु। धन्यवादः प्रशान्त महला महोदयः। अच्छा भवतु, सर्वेभ्यः नमो नमः। व्यासश्री परिवारस्य सर्वे माननीयाः आत्मीयाः सदस्याः, अस्माकम् उपदेष्टारः, सर्वेषाम् एव गुरवः, विशिष्टाः कवयः, आलङ्कारिकाः, साहित्यिकाः, डॉक्टर प्रमोद चंद्र मिश्र महोदयाः, बुद्धेश्वर षडंगी महोदयाः, उपस्थिताः सर्वे अनुसन्धातारः, विद्यार्थिनः, सर्वेभ्यः पुनरेकवारं नमो नमः। अस्माकम् अद्य रमाकान्त शुक्ल महोदयानां कृतिषु एक नारायण पौडेल महोदयाः आधार पुरुष रूपेण स्वकीयम् अभिभाषणं प्रदास्यन्ति इति अन्यतमः आनन्दस्य विषयः। डॉक्टर प्रोफेसर रमाकान्त शुक्ल महोदयाः न केवलं विशिष्टाः विद्वांसः, सुकवयः अथवा सर्वोत्तम पुरुषाः आसन्, अपितु ते न केवलम् एकम् अनुष्ठानम् अपि आसन्, अपितु तेषां समयः एकः संस्कृत साहित्यस्य कृते अभिनवः युगः एव भवति। युगः नाम तैः या रचना कृता, तासु रचनासु किमपि मौलिकत्वम् अस्माभिः अभिलक्ष्यते। लालित्यं, माधुर्यं, भावगाम्भीर्यं सर्वमेव अस्माभिः एकीभूय एकत्र प्राप्यते, तत् स्थानं भवति डॉक्टर रमाकान्त शुक्ल महोदयानां महाकाव्यं वा काव्य जगत्। तत्र देववाणी परिषद माध्यमेन संस्कृतस्य प्रचारार्थम् एकस्मिन् पक्षे विशेषतः आधुनिक कवीनां प्रोत्साहनार्थं तैः बहु कार्यं कृतम्। संघटकत्वेन देववाणी तत्र पत्रिकायाः सम्पादकरूपेण, बहुनां ग्रन्थानां प्रणेतृरूपेण तैः बहु कार्यं कृतं संस्कृतस्य प्रचाराय प्रसाराय, तथा नवीनानां नवागतानां संस्कृतज्ञानां, संस्कृतकवीनां, संस्कृतविदुषां प्रोत्साहनार्थम्। एतत्तु तेषां वैलक्षण्यमेव भवति। तेषां रचनायाः बहवः अंशाः सम्प्रति विभिन्नेषु महाविद्यालयेषु, विश्वविद्यालयेषु, विद्यालयेषु अपि अत्र अध्याप्यन्ते, पाठ्यन्ते, छात्राः पठन्ति, आनन्दिताः भवन्ति। तेषां कविताम् आधारीकृत्य चलचित्र निर्माणमपि सञ्जातम्। ते भवन्ति अस्माकं सर्वेषां सर्वतन्त्र स्वतन्त्राः कवयः, मार्गदर्शकाः। ते तु यशस्विनः, येषां यशक्काये जरा मरणजं भयं नास्ति इति यथा उक्तम् अस्माकं भर्तृहरिणा। अतः तेषां कविता
अमृतमयी भवति। ते स्वयं अमृताः अमराः। तेषां जसक्काये नास्ति तेषां जसक्काये जरा मरणजं भयम्। तेषां तु जरा नासीत्। यदा ते तिरोभूताः सञ्जाताः वैकुण्ठं प्राप्तवन्तः तदा कोऽपि विश्वासं न कृतवान्। यत् एवं भूताः जुवानः कवयः रमाकान्त शुक्ल महोदयाः ते कथं यह धाम परित्यज्य वैकुंठ धाम गच्छति, अदृश्यतां गच्छन्ति, अप्रकटाः भवन्ति इति कोऽपि विश्वासं न कृतवान्। कुतः तेषां शरीरे तादृशम् एक यौवनस्य उद्दामता आसीत्। लेखन्यामपि तत्र युगसुलभ उद्दामतायाः स्वरः सर्वत्र एव अस्माभिः श्रूयते स्म। अतः तेषां रचनाकालः एकः स्वतन्त्रः युगः। संस्कृत साहित्यस्य कृते एक अत्याधुनिकः अत्यद्भुतः युगः। यः युगः अस्माकं भारतवर्षस्य सांस्कृतिक साहित्य विनिर्माणार्थम् एमिहि भवति। देशभक्तिः तस्य कवितायां राष्ट्रीय चेतना, सद्भावना तथा लालित्यस्य जा धारा एतत् सर्वं सम्मिलिततया एव रमाकान्त शुक्ल महोदयस्य कवितासु अस्माभिः प्राप्यते। अद्य ये आधारपुरुषरूपेण योगदानं कुर्वन्ति ते तु तेषां सहकर्मिणः भवन्ति। देववाणी परिषत् मध्ये ते अपि कार्यं कुर्वन्तः सन्ति। विशिष्टाः संस्कृत विद्वांसः कवयः अपि। अतः ते तु सुन्दररूपेण तेषां विषये अद्य स्वकीयम् अभिभाषणं प्रदास्यन्ति। मम एकं निवेदनं भवति जे अनुसन्धातारः वा कवयः वा अध्यापकाः अद्य सन्ति ते तु सावधानतया शृण्वन्तु। कुतः रमाकान्त शुक्ल महोदयाः अस्माकं सर्वेषां प्रेरणायाः उच्चस्वरूपाः भवन्ति। तत्र ते तु न केवलं प्रेरणायाः उत्साहः भवन्ति अपितु उत्साहस्य, उद्दामतायाः, आनन्दस्य तएव भवन्ति मूलस्रोतस्वरूपाः। अतः सर्वे आगच्छन्तु, वयं शृणुमः। तेषां रचनाद्वारा केवलं भारतं भाति, तेषां रचनाद्वारा केवलं समग्र पृथिवी एव भाति। वसुधैव कुटुम्बकम् इति चिन्ताधारायाः क्रियान्वयनं तेषां कवितासु सर्वत्र एव भवति। सर्वत्र यथा जयदेवेन उक्तं सरस कोमल कांत पदावलिं शृणु तदा जयदेव सरस्वतीम्। अतः सरस कोमल कांत पदावलिं शृणु तदा रमाकान्त सरस्वतीम्। रमाकान्त शुक्ल महोदयस्य सरस्वती तादृशी एव सरस्वती जा सरसा सुमधुरा सुकोमला एव भवति। आगच्छन्तु, सर्वे वयं शृणुमः। अधिकं समयम् अहं नेतुं नेच्छामि। कुतः यस्मिन् सभामण्डपे सम्प्रति मम योगदानम् अभीष्टम् अस्ति तत् सभामण्डपमेव आगतम्। तत्रापि अहं सभाकार्ये योगदानं कृत्वा किन्तु अहं श्रोष्यामि। एकनारायण पौडेल महोदयाः रमाकान्त शुक्ल महोदयस्य विषये यत् कथयन्ति तत् शृणोमि। ते अस्माकं सहृदयाः बान्धवाः, ज्येष्ठाः भ्रातरः भवन्ति। ते तु दिवङ्गताः इति अस्माकं विश्वासः न भवति। कुतः यावत् स्थस्यन्ति गिरयः सरितश्च महीतले तावत् रमाकान्तस्य सहस्वरः लोकेषु प्रचरिष्यति। रमाकान्त शुक्लस्य लालित्यस्य स्वरः यावत् चन्द्रार्कौ एव सर्वेषां सहृदयानां कर्णसस्कुलिषु प्रतिध्वनितः भविष्यति इत्यत्र संशयः न
विद्यते। अतः पुनरेकवारं सर्वेभ्यः वरिष्ठेभ्यः प्रवीणेभ्यः नमो वाकं विनिवेद्य कनिष्ठेभ्यः अनुसन्धातृभ्यः अध्यापकेभ्यः विद्यार्थिभ्यः मम शुभाकांक्षाः विनिवेद्य विरमामि विस्तरात्। धन्यवादाः। नमस्कारः। प्रणामाः आचार्याः। भवताम् आशीर्वचनेन वयं कृतकृत्याः धन्याः। यथा भवन्तः श्रुतवन्तः अस्माकम् आचार्याः कार्यव्यस्ताः सन्ति। यत्र कुत्रापि सन्तु तिष्ठन्तु नाम अस्माकम् आमन्त्रणं स्वीकृत्य ते यथासमयम् उपस्थिताः भवन्ति, अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्ति। अपि च अस्य विषयस्य यत् बीजं तदेव संक्षेपेण उपस्थापयन्ति। इति हेतोः आचार्याणां चरणकमलयोः पुनः एकवारं नतिततिः विनिवेदयामि। व्यासश्री परिवारपक्षतः कृतज्ञतां प्रकटयामि। तर्हि इदानीं समयः सञ्जातः। येषाम् अद्य चर्चा विषयः वर्तते पद्मश्री रमाकान्त शुक्ल विरचित काव्येषु गवेषणाधारा। तत्र आलोचनार्थम् उपस्थिताः सन्ति अस्माकम् एकनारायण पौडेल महोदयः। नारायणस्तु एकः इति हेतुः तर्हि सर्वे आगच्छन्तु। एकनारायण पौडेल मुखारविन्दात् वयं सर्वे शृण्मः कथम् अस्माकं कवीनां पद्मश्री रमाकान्त शुक्ल महोदयानां काव्ये गवेषणाधारा वर्तते इति। आचार्याः। ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रक्षुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरण श्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं। प्राणान्नमो भगवते पुरुषाय तुभ्यं। सुधीन्द्रं कौडिन्यं श्रुतिपथवितानाय निरतं षडाचार्यात् प्राप्तं द्वयमनुवरान् श्रीधरगुरोः। सठारे रङ्गार्यस्य च वरकृपा प्राप्तमनघम् अजेऽहं गोविन्दं गुरुवर्गणाग्र्यं कुलपतिं। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतानां तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। पद्मश्री पुरस्कारादिभिः अनेकैः पुरस्कारैः पुरस्कृताः अस्माकं कवीनां शिरोमणयः आचार्याः रमाकान्त शुक्ल महाभागानां चरणकमलयोः सश्रद्धं प्रणतिततिं समर्प्य अथ च अस्याः व्याख्यानमालायाः ये सभापतयः अस्माकं सर्वेषां नवीनानां कवीनानां ते निर्माणकर्तारः एवं विदाः आचार्याः अथ च बहूनां विश्वविद्यालयानां कुलपतिचराः प्रोफेसर हरे कृष्ण सत्पथी महाभागाः अस्माकं तावत् लब्धप्रतिष्ठाः प्रस्तावकाः आचार्याः प्रमोदचन्द्र मिश्र महाभागाः अस्माकं अस्य कार्यक्रमस्य यत्र संयोजकस्य महती भूमिका भवति ते भवन्ति आचार्याः अथ च कुशलसंयोजकाः येषां यस्य प्रावीण्यं वर्तते अस्माभिः किमपि न करणीयं भवति सर्वमपि तैः सम्पादयन्ति एतादृशाः आचार्याः डॉक्टर बुद्धेश्वर षडङ्गी महाभागाः अन्ये समागताः अतिथयः आचार्याः मे मित्राणि च महदिदं प्रमोदस्थानं भवति यत् महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रेण एवं विधा काचित् तत्र व्याख्यान श्रृंखला आयोज्यते। अत्र तावत् सर्वेपि निश्चितरूपेण पुण्यशालिनः सन्ति। संस्कृतविद्यायां प्रवेशः भाग्यात् भवति, न तावत् सर्वे एवं विधाः भवन्ति। येषां विशिष्टं किमपि पुण्यं भवति तेषामेव तत् संस्कृतविद्यायां प्रवेशः, तेषामेव तादृशी मनस्थितिः भवति। जानन्ति भवन्तः अस्मिन् युगे संस्कृतस्य प्रभावः सर्वत्र दृश्यते। जनाः कथयन्ति संस्कृते तावत् दुर्गतिः अस्ति, एवम् अस्ति।
अहं न चिन्तयामि। अयं कालप्रवाहः प्राचीनकाले कालिदासः आसीत्। कालिदाससदृशः कविः इदानीं भवति न वा इति अनन्तरं कदाचित् कोऽपि कथयिष्यति। किन्तु इदानीमपि बहवः कवयः सन्ति, न केवलं रमाकान्तशुक्लः, एवं विधाः अनेके महाकवयः इदानीमपि संस्कृते वर्तन्ते। येषां कवित्वं दृश्यते, येषां प्रतिभा दृश्यते, तेषां संरक्षणं, तेषां श्रवणम् अपि अस्माकं मोदाय भवति। भवतु एतद् यदस्ति तदस्ति, किन्तु अन्ये कवयः न भवन्ति इति नास्ति मम मनीषा। केनापि हिंदी कविना उक्तमस्ति, आत्मा के सौंदर्य का शब्द रूप है काव्य, मानव होना भाग्य है, कवि होना सौभाग्य। पश्यन्तु अस्यां पंक्तौ किं लिखितमस्ति, आत्मा के सौंदर्य का काव्य माध्यमेन आत्मनः संस्कारः क्रियते। अतः अहं स्मरामि वाग्भट्टस्य पद्यमेकमिदानीं, द्वे वर्त्मनि गिरो देव्याः, शास्त्रञ्च कविकर्म च, प्रज्ञोपात्तं तयोराद्यं प्रतिबोधभवमन्तिमम्। अर्थात केचन तावत् एवं विधाः भवन्ति ये प्रज्ञावन्तः भवन्ति, ते शास्त्रे निपुणाः भवन्ति, किन्तु ये प्रतिभावन्तः भवन्ति ते काव्यकर्मणि निपुणाः भवन्ति। काव्यकर्मणि निपुणाः भवन्ति। सा प्रज्ञा एव प्रतिभारूपेण भवति। सा प्रज्ञा का भवति तदपि तत्र तेनैव व्याख्यातमस्ति। स्मृतिरतीति विषया मतिरागामि गोचरा, बुद्धिस्तात्कालिकी ज्ञेया, प्रज्ञा त्रैकालिकी मता। अर्थात एतासां त्रयाणां तत्र समाहारः भवति। स्मृतेः अपि मतेः अपि स्मृतिवान् यः भवति सः सम्यक् पूर्ववर्तीनाम् आचार्याणां सिद्धान्तान् स्मरति। यदा अस्माकं महामुनि पतञ्जलिः महाभाष्यं करोति, यदि पाणिनेः सूत्राणि एव न स्मरति कथं महाभाष्यं कर्तुं शक्नोति? तर्हि पूर्वाचार्याणां सिद्धान्तान् सम्यक् स्मृत्वा तदग्रे कार्यं करणीयं भवति। एतदर्थं इयं या कार्यशाला, इयं या व्याख्यानमाला तद् अत्यन्ता तत्र महत्वपूर्णा भवति। कालम् अनतिक्रम्यैव अहं विषयं प्रति गच्छामि। तावत् रमाकान्तशुक्लगुरूणां मे सत्प्रेरकाः, तेषां सान्निध्यं बहुधा लब्धमपि अस्ति मया। तेषां व्यक्तित्वविषये किमपि वक्तव्यं नास्ति, यतोहि सर्वे जानन्ति एव। को न जानाति संस्कृतविद्वान् संस्कृतज्ञः रमाकान्तशुक्लवर्यान्। अतः संक्षेपेणैव तेषां परिचयः कारयामि। यथोक्तमस्ति तत्र सजातो येन जातेन याति वंशसमुन्नतिम्। अस्माकं भारतीय समाजे वंशस्य अतीव महत्वपूर्णं स्थानं भवति। वंशावली मानवस्य गौरवपूर्ण इतिहासो भवति। इतिहासस्य प्रगतौ आहुतिप्रदानमेव सामाजिक व्यक्तित्वस्य उत्तरदायित्वमस्ति। सामाजिक परम्परां सुदृढतया स्वचारित्रिकबलेन विकासयितुं श्रीशुक्लपरिवारस्य विशिष्टं स्थानमस्ति। वंशप्रकारद्वयेन गतिम् अवाप्नोति, एका जन्मना अपरा च शिष्यपरम्परया, वंशोद्विधा विद्यया जन्मना च। द्वितीया परम्परा अत्र मुख्यभूता वर्तते। शुक्लवंशः उभाभ्यामपि समृद्धो वर्तते। वंशस्यास्य विषये डॉक्टर चंदनलाल पाराशरः लिखति, पवित्रं कुलं यस्य सर्वत्र लोके, प्रधानं धनं संस्कृतं यत्र पुण्यं, व्रतं केवलं संस्कृतं राष्ट्रभाषा, भवेदेतदर्थं महान् अस्य यत्नः। भवेदेतदर्थं महान् अस्य यत्नः। तत्र आचार्याणां जन्म उत्तर प्रदेश प्रान्तस्य मुजफ्फरनगर पदान्तर्गत चरथावल ग्राम वास्तव्य वशिष्ठ गोत्रोत्पन्नः गौड़ ब्राह्मणः पंडित बद्री दत्त शुक्ल कविवर रमाकांत शुक्लस्य प्रपितामह श्रीमती गणेशो देवी च प्रपितामही आस्ताम्। शुक्लवर्यस्य पितामह माई दयाल शुक्लः, पितामही तुलसा देवी चास्ताम्। साहित्य संगीत कला मर्मज्ञः पंडित प्रवरः आचार्य श्री ब्रह्मानंद शुक्ला भवतः जनकः। श्रीमती प्रियंवदा शुक्ला च जननी आचार्याणाम्। गोविंद राम शर्मा मातामह, पितामही इंद्रावती शर्मा मातामही चास्ताम्।
एवं एव तेषां तत्र रमाकान्त शुक्ल महोदयस्य तत्र कृष्णपक्षदशम्यां भौमवासरे पौषमासस्य 24 दिसंबर 1940 ईस्वीय वर्षे उत्तर प्रदेशस्य खुर्जा नगरे अभवत्। कविवरस्य पितरौ स्वर्गीय श्री ब्रह्मानंद शुक्ला श्रीमती प्रियंवदा एवं अस्ति। एवं तत्र स्वनामधन्याः तत्र कविकुलगुरवः डॉक्टर अविराज राजेंद्र मिश्रः महोदयस्य विषये लिखन्ति, तत्र हिन्द्यां लिखन्ति, तत्र तदपि अत्र प्रस्तोतुं वाञ्छामि तेषामेव शब्देषु। डॉक्टर शुक्ल नामना तो रमाकांत हैं ही, दाम्पत्य जीवन में भी रमा के ही कांत है। वे गांधी चरितम तथा नेहरू चरितम जैसे संस्कृत महाकाव्यों के यशस्वी रचनाकार गोलोकवासी आचार्य श्री पंडित ब्रह्मानंद शुक्ल जी एवं श्रीमती प्रियंवदा शुक्ल के तृतीय पुत्र डॉक्टर कृष्णकांत शुक्ल एवं डॉक्टर उमाकांत शुक्ल के अनुज तथा डॉक्टर विष्णुकांत शुक्ल एवं लक्ष्मीकांत शुक्ल के अग्रज हैं। उन पर चंद्रमौली की कृपा है, अभिनव तथा आनंदवर्धन का अनुराग है। तेषां तत्र कर्मक्षेत्रं कवि अध्ययन समकालमेव राधा कृष्ण संस्कृत महाविद्यालय खुर्जायां सन 1960 तम वर्षात् कक्षासु निःशुल्कम् अध्ययनं सम्पादयति स्म। 6 जुलाई 1962 ईस्वीय वर्षे मुल्तानी मलमोदी स्नातकोत्तर महाविद्यालय मोदी नगरे हिंदी विभागे नियुक्तो जातः। भाषा विज्ञान पाली प्राकृत साहित्यादि कालीन काव्यादि विषयेषु प्रवचनम् अकरोत्। तस्मिन् समये तत्र एवं तेषां तत्र कर्मक्षेत्रं प्रारब्धम्। अनन्तरं ते दिल्ली विश्वविद्यालयस्य राजधानी महाविद्यालये ते हिंदी विभागे ते नियुक्ताः जाताः। एवं तेषां व्यक्तित्व विषये किमपि वक्तव्यं नास्ति, परं तत्र डॉक्टर जयदेव जानी रसराजः डॉक्टर शुक्ल महोदयं सरस्वत्याः गगनविहारी हंसमिव वर्णयति, तदपि अत्र प्रस्तोतुं वाञ्छामि। भवदीय मुखं सुचिरं मधुरं भवतो नयने श्रुतिशास्त्र तटे वदनं कविता वनिता हसनं स्मितमस्ति सुधाब्धि समं सरलम् गमनं कविसिंह पदावलिवत् पठनं जनचित्त विनोदकरं कविना भवदीय मुखाब्ज कला कवितान्य कवित्व तुला रहिता कविता रसराज सुधा सरणी कविता श्रवणात् जनता जगतां दयतेथ विचार विहार वरे गगनेश्वर सानुभवेन सदा। डॉक्टर शुक्लस्य यदापि दर्शनं भवति सर्वदापि कविवरस्य विविधाः व्यक्तित्वस्य पक्षाः अक्षिसात् क्रियन्ते स्म। यदा यदा भवति स्म कदाचित् कवि विद्वन्मण्डल मण्डनायमानः मूर्धन्यो विद्वान् प्रतीयते, तत्क्षणमेव सः हासमूर्तिः प्रतीयते। कदाचित् अयं गुरुः, कदाचित् सुहृत्, कदाचित् संगीतकारः, कदाचित् लेखकः, कदाचित् च परामर्शदातृरूपेण अस्माकं दृष्टौ समायाति। एवं तेषां कृतयः बहवः सन्ति, तेषु केचन एव केषाञ्चन एव रचनानां तत्र उपस्थाप्यते। सर्वदा स्वीय काव्येषु लोककल्याणमेव वर्णितं। काले काले भवतु सुखदा वृष्टिरस्मद्धरायाम् इत्यस्य केवलम् एकम् उदाहरणं विद्यते। सर्वो दुर्गं तरतु सकलो मद्रमोतु लोकः। एतादृशानि भद्रकारकाणि वचनानि सर्वदैव कालिदास काव्येषु दृश्यन्ते। येन तेषां मनीषा स्पष्टी भवति। सकल जनता मंगलकामना एव कालिदासस्य अभिलाषा। सच्चित्ते चित्ते राजते। कालिदासस्य भावना विश्वबन्धुत्व भावना वर्तते। तत्काव्येषु एकत्र स्वभर्त्रा विप्रलब्धा सीता विभाति, अन्यत्र भरतजननी शकुन्तला क्वचित् तान् सिञ्चन्ति। शैलकन्या पार्वती एतादृशैः रम्यवर्णनैः काव्यैः कविकुलगुरु कालिदासः विभाति। कविना रमाकान्त शुक्लेन कवेः गौरवगाथा लघुकवितायां मुखरीकृता। कवेः संकल्पना दीर्घतरा वर्तते। चक्षु श्लोकेषु कविवाणी मेघदूत अभिज्ञान शाकुन्तलम रघुसदृशाणां ग्रन्थानां संक्षेपेण वर्णनं विदधाति।
एकत्रास्ते भरतजननी विप्रलब्धा स्वभर्तृबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षा विप्रपन्नस्तनुभिरवतु विस्वस्ताभिरष्टाभिरीश। तत्र अष्टानां मूर्तीनां कीर्तनं रामसेतोः कीर्तिं च प्रसारयितु कवेः कालिदासस्य कीर्तिः अतुलनीया विद्यते। अस्माकं समेषां पूज्यः कालिदासः राजतां समेषां हृत्सु अमरतां प्राप्नुयात् इत्येव कवेः आशयः। तत्र साक्षात् प्रणत सुखदं बन्धमानोष्टमूर्तिं गृह्णन् काव्ये सुवहिमनगं कीर्तयन् रामसेतुं गृह्णन् पक्षं सकलजनता साध्यहीनः प्रवृत्तेः अस्मत्पूज्यः कविकुलगुरुः कालिदासः। मन्दाक्रान्तात् छन्दसि रचितायाम् अस्यां कवितायां 4 श्लोकाः सन्ति। ये च कवेः कालिदासस्य मेघदूतं स्मारयन्ति। कवेः संवेदना महापुरुषाणां चरणकमलेषु कृतज्ञतारूपं पुष्पगुच्छं समर्पयति। कविता तत्र 2017-1-2007 तमईस्वीय वर्षे कविना विरचिता। तस्मिन्नेव दिने च राजस्थान संस्कृत तत्र अकादम्या मनोहरपुरे आयोजिते संस्कृत कवि सम्मेलने अपि आचार्येण श्राविता। तत्र आचार्याणां काव्येषु तत्र देश प्रदेशानामपि तत्र परकरचनानाम् अपि रचना वर्तते। तेषु अपि अन्यतमः तत्र अस्ति धर्मक्षेत्रे कुरुक्षेत्रे इति। तत्र धर्मक्षेत्रे कुरुक्षेत्रे शीर्षकान्विता रचना आर्यात् छन्दसि विरचिता अस्ति। अस्यां रचनायाम् 8 श्लोकाः सन्ति। कुरुक्षेत्रे तत्र काचित् तत्र व्याख्यानमाला तत्र समायोजिता अस्ति। तत्र ते भागग्रहणाय कवि कुरुक्षेत्रनगरं गतः तदा ते तत्र श्रावितवन्तः। तत्र प्राच्यविद्या समुपासकानां समवायः कविं प्रेरयति। काव्यलेखकाय विदुषां समवायः समग्रमपि भारतम् एकत्वसूत्रे बध्नाति। तथा यथा तेन लिखितमस्ति एकनीडमिव जातं धर्मक्षेत्रं कुरुक्षेत्रं नानास्थानसमागत विद्वत् कविभिर्द्विजैर्लसितम्। तत्र कवितायां कवेः संवेदना वृत्तिहीन समस्याग्रसित युवकैः साकं विद्यते। ये प्राच्य विद्यां पठित्वा अधुना मार्जनी कर्म संपाद्य जीविका निर्वाहं चिकीर्षन्ति। एतादृशी वार्ता पत्रेषु द्रष्टुं शक्यते। कवेः संवेदना श्लोकाकारम् आयाति। शास्त्रीय विद्या वारिधि सदृशोपाधिभिरलङ्कृता विबुधाः जठराग्नेः पूत्यर्थं बहुकर कर्माप्तये सोत्काः। अस्माकं भारतं विविध समस्याप्लावितो वर्तते। अशिक्षा बुभुक्षा अवृत्ति समस्याः युवकान् आतंकवाद प्रवृत्ति वृत्तिं स्वीकर्तुं प्रेरयन्ति। सर्वकारोऽपि स्वार्थमेव चिन्तयति न तु परार्थम्। विनयाधान सुरक्षा परणात्मक कर्म नो कुरुते केन्द्रीयं प्रान्तीयं शासनमध्यात्मरक्षणायोत्कम्। प्राच्य विद्या समुपासकानां समुचित वृत्त्यात्मक निर्वाहार्थं यदि शासनं सर्वकारश्च चिन्तनं न करिष्यति तर्हि कथं प्राच्य विद्या जीविता स्यात् इत्येतद् अर्थं कवेः कविता चिन्तयति। तद्यथा तेन प्रतिपादितं प्राच्यसु विद्याधारी समुचित वृत्त्यात्मक निर्वाहं कर्तुं लभता। तत्र जीवन दर्शन चिंतन परक रचना अपि विरचिताः। तेषु तत्र भवति अन्यतमः किं जीवनं ते इति रचना तेषां वर्तते। किं जीवनं ते शीर्षकान्विता रचना उर्दू गजल शैल्या अनुकरणं करोति। अयं मुक्तकानां समूहः वर्तते। सर्वाण्यपि मुक्तकानि स्वतन्त्राणि सन्ति। गलज्जलिका शैल्यां लिखितेषु मुक्तकेषु जीवनस्य सफलतायाः साधकतत्त्वानि उल्लिखितानि सन्ति। क्वचित् हास्यव्यङ्ग्योऽपि तत्र प्रदर्शितः। कविना अस्याः रचनायाः वाचनं सर्वप्रथमं तत्र उत्तरप्रदेशे एव तत्र कृतमासीत्। कवेः प्रारम्भिकी एव पंक्ति मानवं चिन्तन मननार्थं विवशीकरोति।
यत् किं जीवनं ते एतेषु मुक्तकेषु प्रदत्ता शिक्षा चिन्तन मात्रेणैव मानवस्य जीवनं सफलयितुं शक्नोति। तत्र ते लिखन्ति मनसि चिन्तय सखे किं जीवनं ते रहसि शीलय सखे किं जीवनं ते एतेषु मुक्तकेषु सुभाषितानि मानव जीवने अनुभूतिपरा सत्यता साहित्यस्य अभूतपूर्वाः शिक्षाः शाश्वत मूल्यानि सांस्कृतिक निष्कर्षाः वेद दर्शनस्य च तत्त्वानि सम्मिलितानि सन्ति। देशे प्राप्ते निर्वाचने नेतॄणां भिक्षुकत्वं किंच प्राप्ते शासने तस्या एव जनतायाः आकांक्षायां कटाक्षः क्रियते। तादृशेषु नेतृषु कवेः कटाक्षः तेषां प्रबोधनाय भवतु। तत्र अहो दैनन्दिनी मतयाचना ते बनीपक नेत्रिवर किं जीवनं ते त्वया यदि शासना सन्धिमवाप्य न लोको रञ्जितः किं जीवनं ते। कविः तान् अमात्यानपि सावधानं करोति, ये च लोककल्याणाय न किमपि कुर्वन्ति। अमात्यपदं तु नितान्तमस्थायि वर्तते, पदेन न कोऽपि महान् भवति, कार्येण महत्ता आयाति। नेत्रीणां भाषणं जनाः अनर्गलं मन्वते। सुरक्षितमस्ति नो पदमपि फलार्थम् अहो मन्त्रप्रवर किं जीवनं ते अयं श्रोता न बोधति भाषणं ते अनर्गलजल्पिनः किं जीवनं ते। अस्माकं परम्परायां तु दीनानां सेवा महत्पुण्यदा आसीत्, परमद्य स्वार्थवशात् पुण्यत्रीणामेव सेवायां रताः दृश्यन्ते चाटुकाराः। तान् धिक्करोति कविः रमाकान्तशुक्लः। नदीनः सेविता शुद्धेन मनसा पुण्यत्रीन् सेवसे किं जीवनं ते। कवेः दुःखितेषु दीनेषु आस्था तत्र दिग्गोचरी क्रियते कवितायां। गुरुषु मातृपितृष्वपि कवेः अविचला श्रद्धा वर्तते। कवि हृदये वेदानुकूलायाः संस्कृतेः दर्शनं भवति। भारतस्य प्रतिष्ठायाः कारणानि अपि कविः भातिमे भारताख्ये काव्ये निगदति। गुरो पुत्रोर्न चरणा वन्दिताश्चेत् अहंकारात् त्वया किं जीवनं ते। अहंकारात् अनन्तरं प्रेम भावस्य जागरणं भवति। स्नेहवर्णने तु सर्वेषामपि साहित्यिकानां वर्णनगोचरता दृश्यते। कविरपि प्रेमरहितं जीवनमेव न मनुते। न कश्चित् प्रेम बन्धे त्वाम् अवध्नात् वृथा जीविन् सखे किं जीवनं ते। कविना प्रेमरहिता जना मृल्लोष्टसंज्ञया लक्षिताः, किंच प्रियां विना तु चन्द्रोऽपि व्यर्थः। तत्र निशीतं नैव मधु प्रेम्णः कदाचित् विरस मृल्लोष्टरे किं जीवनं ते। वृथा चन्द्रो वृथा मधुयामिनीयं न पार्श्वे ते प्रिया किं जीवनं ते। कवेः स्नेह भगवतो वन्दनां करोति, सहैव जन्मभूमेः वन्दनार्थं प्रेरयति जनान्। कविः विश्वभ्रमणशीलान् जनान् भारतदर्शनार्थं प्रेरयति। यदि भारतं स्निग्धमनसा न दृष्टं चेत् किं जीवनम्। तत्र अग्रे कविः तत्र रमाकान्त वर्याः प्रतिपादयन्ति, न दृष्टं भारतं स्निग्धेन मनसा अहो विश्वभ्रमिन् किं जीवनं ते। कवेः राष्ट्रप्रेम तस्य सर्वास्वपि कवितासु दृश्यते। स्वदेश सेवायै कविः कटिबद्धो वर्तते। स्वदेशस्य सेवा प्राणार्पणेनापि करणीया। स्वदेशस्य स्वाभिमानो मानवस्य स्वाभिमानो वर्तते। देशसेवा पराङ्मुखान् धिक्करोति कविः। स्वदेशः सेवितो न प्राणप्रणतः विकत्थन धूर्तरे किं जीवनं ते। भौतिक जीवने स्वास्थ्यं सर्वोत्तमं धनं भवति वर्तते। यदि स्वास्थ्यरक्षा न भवति तर्हि प्रधानतत्त्वम् अर्थोऽपि न सञ्चीयते। स्वर्णादि आभूषणानि केवलं बाह्यसुखं प्रददति, आन्तरिकं सुखं तु स्वास्थ्यमेव ददाति। अतो स्वास्थ्यं नास्ति चेत् किं जीवनं। न चेत् पार्श्वे सखेते स्वास्थ्यवित्तं धनैरैतैरलं किं जीवनं ते। न दुग्धं माहिषं व्यायामिनस्ते सुलभमास्तेन वहं किं जीवनं ते। हृष्टपुष्टेन शरीरेणापि दुष्टहननं न कृतं चेत् को लाभः। कविः सर्वदा परोपकाराय सदाचारस्य च पक्षं स्वीकरोति। परोपकारेणैव सदाचारेण एव जीवने यशः प्रसार्यते। विषकुम्भं पयोमुखमिति लोकोक्तिं चरितार्थयतां जीवनमपि निन्द्यमेव। मनोभावो न निर्द्वन्द्वं प्रकटितः कपटचारिं त्वया किं जीवनं ते।
कृतघ्नस्त्वं कदाचारः पिशुनता इमे त्वद्बान्धवाः किं जीवनं ते मुखे मधुते मनसि ते कालकूटा तृणावृतकूपरे किं जीवनं ते मानव जीवनस्य महत्वपूर्णानि मूल्यानि सुसंस्कार सदाचरण कर्मनिष्ठा सहृदयता सौहार्द दया क्षमा धैर्य देशभक्ति सुशिक्षा धर्माचरणानि विद्यन्ते एतैः मूल्यैः एव मानवता विकसिता जायते किंच जीवने दुर्व्यसन आलस्यादीनि तत्त्वानि जीवनं भस्मसात् कुर्वन्ति न दाक्षिण्यं न सौशील्यं न कीर्तिः न सेवा नो दया किं जीवनं ते विपदि धैर्य तथाभ्युदये क्षमा नो न वा युधि विक्रमः किं जीवनं ते स्वयं नष्टः परान्नाशयसित् नित्यं व्यसनशतशालिनः किं जीवनं ते मुखे ते मक्षिका कुर्वन्ति भिक्ष भिन्न भिन्न न चोड्डायसीरे किं जीवनं ते मानव जीवने साहित्य कलायाः विशिष्टं महत्त्वं वर्तते एतेन मनुष्यः स्वाभिलषितं जीवनं प्राप्य श्रेष्ठतरं करोति अन्यान्य जनानां जीवनमपि सरसं करोति नवसर्जनं च प्रशस्यति संस्कृत साहित्ये तु कला साहित्यादि विहीनस्य न कापि गतिः स तु पशुतुल्यः मन्यते संस्कृत भाषायाः ज्ञानमपि मानवाय ऐतिह्यम् आनन्दं प्रयच्छति न साहित्यं न संगीतं कला वा न रासिक्यं न चते किं जीवनं ते त्वया स्वान्तः सुखार्थं देववाणी न पठिता न श्रुता किं जीवनं ते अन्ते च कविना संस्कृत पत्रपत्रिकाणामपि जीवने महत्त्वं वर्णितम् अर्वाचीन संस्कृतस्य पठन पाठनं श्रवणं च जीवने नूतनं दिशं प्रदर्शयति अस्य काव्यस्य सूक्ष्मतया समीक्षणेन कवेर्जीवनं दृष्टिपथम् आयाति स्वीया अनुभूतिरेव कविना पुस्तके लिखिता कवेः आन्तरिकं बाह्यं च व्यक्तित्वं कवितायां मुखरीभूतं कवितायाः पठनेन मानवस्य दिक् परिवर्तिता चेत् किं जीवनं जीवनस्य एकैकमपि व्यावहारिकं पक्षम् उत्थाप्य कविः पाठकानां सम्मुखं स्थापितवान् कवेः कार्तज्ञं तु अस्माभिः प्रकटनीयम् एव कवितायाः पाठनार्थं प्रतिजनं प्रेरणीयम् इदम् अस्माकं कृते कवेः पाथेयं वर्तते जीवनस्य प्रत्येकमपि पथि व्यवहारसरणीम् इयं कविता परिवर्तिष्यति इति मन्ये उर्दू छन्दसि हिन्द्याः सुमेरुच्छन्दसि च लिखितायां कवितायां 140 पद्यानि सन्ति कवितायाः भाषा सरला मधुरा च वर्तते आचार्याणां तत्र रमाकान्त शुक्लगुरूणां तत्र एकम् अन्यत् तत्र अन्येका कविता वर्तते शास्ति महाकुम्भे इति तत्र कुम्भमेलापकं न केवलं भारतस्य अपि तु समस्तस्य विश्वस्य बृहत्तमं मेलायकं भवति अयं महाकुम्भः हरिद्वारे उज्जैन्यां नासिके तीर्थराजप्रयागे च भवति तत्र अस्यां कवितायां कविः प्रयागे अवस्थितो न विद्यते प्रयागराज इलाहाबादस्थ महाकुम्भस्य वर्णनं च करोति अयं शिशिर ऋतौ जायमाने मेलापकेऽस्मिन् अंधविश्वासवशात् बद्धमूलास्थावशात् वा जनाः शीतले जले अवगाहन्ते महाकुम्भे ग्रहाणामपि गतिः काचित् विशिष्टा एव भवति कविः तद्वर्णनं करोति तद्यथा स्थिता सूर्यस्तथा चन्द्रो मकररासौ गुरुर्मेषे वृषे वा द्वादशाब्दानन्तरं स्नामो महाकुम्भे महाकुम्भे हिन्दू सन्यासीनां दलानि एकैकं कृत्वा जले आत्मानं निमज्जयन्ति सर्वतः प्राक् नागा सन्यासीनां दलं स्नाति तथा सन्यासिनः स्वदलानुसारं तत्र अखाड़ा सर्वप्रथमं जूना अखाड़ा निरञ्जनी अखाड़ा एवं क्रमेण स्नान्ति तेषाम् अनन्तरं गृहस्थानां क्रमो जायते कविवर रमाकान्त शुक्लोऽपि अस्मिन् मेलापके स्नातुं गन्तुकामः आसीत् परं कार्यवशात् न गतः तत्दृश्यं पाठकानां दर्शयति स्वीय रचना चक्षुर्भ्यां महाकुम्भस्य अलौकिकं दृश्यम् अपूर्वं दृश्यं यत्र मानवानां जलधि रूपा आस्था गागर में सागर
इति आभाणकानुसारम् एतस्य सौन्दर्यं वर्धयति। महाकुंभ नामके मेलापके सर्वेपि सम्मिल्य एकत्र जले निमज्जिताः भवन्ति। एतत् रहस्यं न कोऽपि जानाति, विद्वांसः तद् रहस्यं समीक्षन्ते। महाकुंभ मेलापकस्य कृते न कश्चिदपि प्रचारः आचर्यते, तथापि एतावान् जनसमूहः महदानन्दम् अनुभवति, मोक्षाय न प्रकल्पते। महाकुंभादेव इदानीं राष्ट्रगरिमा जातोऽस्ति, वयं सर्वे एकीभूताः जाताः। तद्यथा तत्र अहो मे राष्ट्रगरिमा येन जीवामो वयं सर्वे विभिन्ना एकतां याता मिलामो वै महाकुंभे यत्र समस्तं विश्वं भवत्येकनीडम् इति वेदवाक्यस्य सिद्धता अत्र तत्र दृश्यते। अर्थात् संपूर्णस्यापि विश्वस्य जनाः अत्र निमज्जन्ते, तत्र महाकुंभे निमज्जन्ते आत्मानं। महाकुंभात् कश्चन विशिष्टः सन्देशः विश्वे प्रसार्यते, ससन्देशः विश्वं भवत्येकनीडम् इत्येव अस्ति। समग्रमपि विश्वं भेदभावना रहितो जायेत इत्येव कामयते कविः। महाकुंभे आबालवृद्धाः सर्वे स्नान्ति। अनेन किञ्चन विलक्षणं दृश्यं दृश्यते। अथ च नव्यानां यन्त्राणाम् उपकरणानाम् अपि संयोगो भवति, येन कुम्भस्य सुचारुतया दर्शनं कर्तुं शक्यते। दूरस्थैरपि जनैः तद्यथा नूतनाभ्यामिह मिलित्वा साध्यते योगः। भवन्मुग्धोऽवलोकय नूतनामाभां महाकुम्भे योगश्चित्तवृत्ति निरोधः इति पतञ्जलि वचनं साधयतो जनान् महाकुंभे पश्य। अन्ते कवि कथयति, अहं न गतः त्रिवेण्यां महाकुंभे, मन्ये कविना दूरदर्शने प्रसारितं दृष्टं स्यात्, किंच स्वकीय रचनया एव कवि निमज्जितो दृश्यते। कवितायाम् अस्यां तत्र 17 पद्यानि विद्यन्ते। सर्वाण्यपि पद्यानि हिन्द्याः विधातेति नाम्नि छन्दसि तत्र अथवा उर्दू छन्दसि तत्र विद्यन्ते। तत्र मधुपवृत्तिः इति अन्यतमा रचना। मधुपवृत्ति इत्याख्या कविता तत्र सर्वशुक्लोत्तरायां सर्वप्राचीना विद्यते। न केवलम् इयं कविता तत्र प्राचीना, परं कवेः प्राचीनतमासु अपि प्राचीना विद्यते। इयं कविता कवेः छात्रजीवनस्य रचना वर्तते। प्रसादगुणोपेता माधुर्यगुणोपेता च इयं कविता कश्चित् अलौकिकम् आनन्दं प्रददाति। युवावस्थायां लिखिताम् इमां कवितां पठित्वा काचित् हिन्दी भणिति स्मर्यते, होनहार वीरवान के होत चिकने पात है। कविः कविता माध्यमेन सुख्यातस्य मिलिंद महोदयस्य चरित्रं निन्दति। अयं चञ्चलो भ्रमरः अपरामेव कलिकां चुम्बति, सर्वत्रापि नूतनायाः कलिकायाः रसं पिबति, पीत्वा नवं सुधारसं पातुं लालायितः भवति। कवि लेखन्याः मधुरं पद्यं द्रष्टव्यं वर्तते। तत्र पीत्वा रसं नवसुधा मधुरं मदीयं पुत्र प्रयासि वदति सत्यमये मिलिंद मालिन्यमेव वपुषो मनसश्च तेत्र जाने धुनेति कलिका विललापकापि। इयं कस्याश्चित् कलिकायाः विलपन्त्याः उक्ति, मम मधुरं रसं निपीय हे रसिक मिलिंद, किमर्थम् अनुचितं प्रयासि, तव शरीरे मनसि च कलुषतां पश्यामि अहम्। वस्तुतः तत्र अत्र कविः भ्रमरमाध्यमेन दुर्वासना परिपूतानां जनानाम् अस्थिरवृत्तिं प्रदर्शयति। तादृशः मानवः भ्रमरवत् एव भवति। कदाचित् तत्र स पूर्णतया तृप्तिं नानुभवति। कुत्रापि ये दुश्चारित्र्याः भवन्ति, विविध विषयेषु अनुरक्ताः भवन्ति, ये च आसक्ताः भवन्ति, ते तु भ्रमरसदृशाः एव। तैः तु इयं मधुपवृत्तिः त्यक्तव्या एव। सम्यक् एव उक्तं कविना। तत्र नाना प्रसून कलिकासु मुदा मिलिन्दः, कृष्णोऽपि रक्तमनसा भ्रमिमा तनोति। सत्यं वदन्ति कवयो न हि चञ्चलानां, कापि स्थितिः रुचिरा भवतीह लोके। कविः मिलिंद माध्यमेन तान् बराकान् मधुपवृत्तियुतान् निन्दति। तद्यथा बालामसीमरसरासियुतां जनाये स्वीयैर्वचोभिरमितैः परिलोभयन्ति,
ते सत्यमेव परकीय गुणान् अभिज्ञा निन्द्या भवन्ति शुचिराय मिलिन्द विद्धि। इमामेव मधुपवृत्तिम् अधुना बलात्कारादि कुकृत्य जननीं मनुते। एतत् पंक्ति लेखकः कविः सत्यां युवावस्थायामपि उपदेशवाक्यैः निन्दितवचोभिश्च मधुपवृत्ति सदृशैः कविता कामिन्या जनान् सन्मार्गोपदेशं करोति इति आनन्दं जनयति। कवितायां बराक भ्रमिमातनोति दुर्वासना कलितचञ्चलमानसाः भावाबबोध विधुरा सदृशाः शब्दाः सशक्ताभिव्यक्तये बिम्बरूपाः सन्ति। यतो हि वराक शब्दकथनेन चञ्चलता दुष्टता अभिव्यज्यते। तथैव अन्यैरपि शब्दैः तत्तद् विषय अभिव्यञ्जते। तत्र आचार्येण तत्र प्रणम्याः कारगिलवीराः शीर्षकान्विता रचना कारगिल रणक्षेत्रे भारतरक्षकाणां वीराणां कृते कार्तज्ञं समर्पयति। या कापि घटना समकालीनं घटनाचक्रं प्रभावयति सा कवेः वर्ण्यविषयिणी जाता। अस्यां कवितायाम् अस्माकं वीरसैनिकानां शौर्यगाथा वर्तते। यैश्च गूढप्रवेशिनां संहारः कृतः। कविना वीराणाम् आत्मोत्सर्गस्य वर्णनं कवितायां वीरः वीरेण पूज्यते इति रूपेण कृतमस्ति। एवं प्रतीयते यत् कविः कारगिल क्षेत्रे गत्वा प्रत्यक्षं वर्णयति। कारगिल क्षेत्रे प्रविष्ट शत्रूणां निष्कासनाय तत्र कारगिल वीराणां समर्चनाय कवेः उद्घोषः। अकस्मात् प्राविशन् नस्वद्गृहे गूढप्रवेशाय स्वदेशात्तान् बहिष्कर्तुं प्रचेलुः कारगिलवीराः। बटालिक द्रास मस्को कक्सर क्षेत्रेषु अस्माकं वीराणाम् उत्साहः अभूतपूर्वः वर्तते। तत्र आचार्यः तत्र वर्णयन्ति बटालिक द्रास मस्को कक्सर क्षेत्रेषु लीनानां रिपूणां दुर्दशां चक्रुः समिद्धा कारगिलवीराः। तत्र आचार्येण तत्र पाकसैनिकेषु ते ये कृतान्ता इव वर्तन्ते अस्माकं वीराणां तत्र प्रहाराः ते तत्र वर्णयन्ति। दिशन्तो दुर्विषा पाककी तवानां प्रयाणैस्वैः जगर्जु दुर्गम क्षेत्रे कृतान्तः कारगिलवीराः। को न जानाति तं कारगिल युद्धं यत्र तत्र वीराणाम् अनेन उत्साहेन समर्पणेन च भारतीय जनमानसे शौर्य जागरणं कारितं कविना। तत्र अरिन् विद्रावयामाशु शठान् शिक्षापयामासु खलान् पद्ध्वंसमायासु प्रणम्यः कारगिलवीराः। अहो मे मातृभूमे रक्षणार्थं स्वीय सर्वस्वं बलिं चक्रुः कथं ते विस्मृताः स्युः कारगिलवीराः। कवेः श्रद्धाञ्जलि वीराणां स्मरणं प्रतिपदं कारयति। अस्माकं वीराः पाकनागानां कृते नकुलाः मयूराः वैनतेयाः इव वर्तन्ते। अस्माकं वीराः सिंहाः सन्ति। तत्र शठे साठ्यं समाचरेत् इत्यस्य पाठोऽपि कारगिलवीरैः पाठितः। शठे साठ्यं विधेयं दुर्जनः साम्येन चोपकृतैः वदार्हश्चातदायि वेदयन्ते कारगिलवीराः। वीररस समन्वितायाम् अस्यां कवितायां कारगिलवीराणां गौरवं गायति कवि नतमस्तको वर्तते। सः पाकिस्तानं पाकसैन्य प्रमुखं च सावधानं करोति। शृणुध्वं पाकनेतारः शृणुध्वं पाकबलपत्तयः यदिच्छथ तदा नो कोपनीया कारगिलवीराः। शृणुध्वं निस्त्रपा आतङ्कवाद प्रेरिता मूढाः इमे जाग्रति दीवानक्तं सशस्त्रा कारगिलवीराः। कविना तत्र निरलसानां भटानां कर्तव्य निर्वहणताया राष्ट्रभक्तेश्च वर्णनम् अकारि।
कवेः सन्देशः दुर्जनः उपकारेण न शाम्यते इति वीराणां कृते वर्तते। मातृभूमेः रक्षार्थं वीरैः स्वीयं सर्वस्वम् अर्पितं, किञ्च भारतम् एकतासूत्रे गुम्फनस्य महत्कर्म सम्पादितं। सौरवकालीय हनीफुद्दीन सदृशाः वीराः स्मर्तव्याः एव। हनीफुद्दीन सौरवकालीयाहु जास्ताथा सान्ये महोत्साह रवेर्मण्डनमविन्दन् कारगिलवीराः रणोत्कटविचक्ताङ्का अप्यदम्योत्साह परिपूर्णाः जिगीर्षा पूरितात्मानः प्रचण्डाः कारगिलवीराः। कविता पठनेन तत्र आध्यात्मिकदृश्यं स्मृतिपथम् आयाति। अस्माकं सैनिकैः साकं यद् दुर्व्यवहारकर्म समाचरितं तत्तु सर्वथा अपि कुत्सितं न्यक्कृतं च। भटानां शरीराणि धूम्रदण्डिकया ज्वालितः, तत्करणेषु रक्तलोहदण्डं स्थापितं। तेषाम् अक्षिण्यपि ज्वालितानि दन्ताः अस्थीनि च त्रोटितानि, तेषां गुप्ताङ्गमपि तैः कर्तितं। दानवतायाः नग्नताण्डवं सम्पादितं, पाकिस्तानेन मानवाधिकाराणाम् उल्लङ्घनं कृतं। तत्र जिनेवा सन्धिरपि उल्लङ्घितः। सौरवेण साकम् अर्जुनराव भवरलाल बगारिया भिखारां भूलारां नरेशसिंहानां शताङ्कानि शरीराणि मानवाधिकाराणाम् उल्लङ्घन साक्षिभूतान्यासन्। सौरवकालिया महोदयेन साकं पञ्चसैनिकाः सप्ताहत्रयं यावत् निर्ममा निर्वचनीय यातनाभिः मारिताः। तत्र 1999 तमे वर्षे तेषां शताङ्गानि भारताय समर्पितानि। सौरवस्य जनकः एन्.के. कालिया महोदय तद्दृश्यं स्मृत्वा अद्यापि अश्रूणि प्रवाहयति। महद्दुःखानुभूतिः तस्य जायते। ततः आरभ्य स अन्ताराष्ट्रीय न्यायालये पाकसैनिकान् दण्डार्थं प्रयतते। कांग्रेस सपा भाजपा सदृशानि दलानि अपि तत्साहाय्यं नाचरितवन्तः। कालिया महोदयेन अन्तर्जालमाध्यमेन अपि एतदर्थं कार्यं प्रारब्धम्। तेन तत्र पेटिशन् ऑनलाइन काम LT कालिया पेटिशन् HTML इत्याख्य अन्तर्जाले अन्ताराष्ट्रियाभियानं सञ्चालितम्। तत्र केन्द्रीय सर्वकारेण जुलाई 10-20 तारिका कारगिल विजयोपलक्ष्ये विजय दिवसत्वेन उद्घोषिता। तत्र कारगिल युद्धे अनेकैः सैनिकाः वीरगतिं प्राप्ताः। कविशुक्लस्य राष्ट्रप्रेमपरक प्रत्यग्र रचनाया यत्र कविकर्मणः जीवनं दर्शनं भवति तत्रैव भारतीय हृदयेषु राष्ट्रीयतायाः भावोऽपि अभिव्यज्यते। रमाकान्त त्वया चान्ये कवीन्द्रैरीडिता काव्ये सदा स्थास्यन्ति पूजार्हा अमर्त्या कारगिलवीराः। प्रशंसनोपेक्षा सर्वैर्भूता अद्य सैनिकपरिवाराः कारगिलवीराणां परिवारस्य उत्साहवर्धनेन एव तान् प्रति श्रद्धाञ्जलि सत्यपूरितो भविष्यति। अनेन एव वीराणामपि उत्साहवर्धनं भविष्यति। विजातिच्छन्दसि रचितायां कवितायां 30 पद्यानि सन्ति। अस्याः रचनापूर्तितिथि वर्तते 26/8/1999 संभवतः वर्तते। इयं कविता राष्ट्रप्रेम परिपूरितानां राष्ट्रसमुपासकानां कृते आनन्ददायिनी वर्तते। सहज शैल्याः प्रयोगः कवितां जनसामान्यवेद्यां करोति। कवेः भावाः प्रत्यक्षम् इव प्रतिभान्ति। कालः अस्ति वा? समापयतु इदानीं। तत्र अवसरः प्रदत्तः। एतदर्थं सर्वेषां तत्र कार्तज्ञं प्रकाश्य अत्रैव स्वकीयां वाचां तत्र अवसारयामि। नमस्करोमि। धन्यवादः। धन्यवादः एकनारायण पौडेल महोदयः। भवान् सम्यक् रूपेण अत्र विषयम् उपस्थापितवान्। अत्र आदौ भवान् कवेः परिचयं, तेषां वंशपरिचयं, पुनश्च कवेः शिक्षाविषये एतत् सर्वम् उपस्थापितवान् भवान्। तत्र कवेः जन्म कुत्र अभवत् अस्मिन् विषये भवान् सम्यक् उक्तवान्। तत्र कवेः माता प्रियंवदा, पिता ब्रह्मानंद शुक्लः आसीत् इति भवान् आलोचितवान्। पुनश्च तत्र कथम् अस्माकं कविः राजधानी महाविद्यालये
दिल्ली विश्वविद्यालयस्य अधीने यः राजधानी महाविद्यालयः वर्तते तत्र कथं हिंदी विषये अध्यापकस्य कार्यम् आदौ कृतवान् अस्माकं कवि तस्मिन् विषये अपि भवान् आलोचितवान्। पुनश्च कवेः याः कृतयः सन्ति तासु कविताकृतिषु राजतां कालिदासः अस्मिन् विषये बहु सम्यक् आलोचितवान्। तत्र कालिदासः कथं भारतस्य भूगोलविषये बहु संस्कृतिविषये तत्र आलोचितवान् तस्मिन् विषये अत्र कवितायां कथं प्रतिफलनम् अस्ति अस्मिन् विषये आलोचितवान्। पुनश्च धर्मक्षेत्रे कुरुक्षेत्रे इति अपरा या कविता वर्तते तत्र कथम अस्माकं मनुष्याः युवानः वृत्त्यर्थं कथं निकृष्टतरां वृत्तिम् आचरन्ति अस्मिन् विषये भवान् सम्यक् आलोचितवान्। पुनश्च किं जीवनं ते अत्र बहु समालोचना वर्तते। तत्र नेतॄणां समालोचना वर्तते, जनानां समालोचना वर्तते। अत्र कवेः आशयः स्पष्टः वर्तते अस्मिन् विषये। पुनश्च मधुपवृत्ति एका भवति कविता, या कविता छात्रावस्थायाम् अस्माकं कविः रचितवान् अस्मिन् विषये भवान् सम्यक् आलोचितवान्। तत्र कथम् अस्माकं युवानः मधुपवृत्तिम् आचरन्ति अस्मिन् विषये तत्र वर्णनं वर्तते। कारगिलवीराः अत्र कथं देशभक्ति प्रस्फुटितः अस्ति, कथं पाकिस्तानी सैनिकाः अस्माकं भारतीय सैनिकानाम् उपरि अत्याचारं कृतवन्तः, तत्र ये देशसेवार्थं प्राणत्यागं कृतवन्तः तेषां पितरः तेषां ये सैनिकानां पितरः भवन्ति ते कथं तत्र विचारार्थम् इदानीमपि युद्धं कुर्वन्ति अस्मिन् विषये अत्र सर्वं कवितायां प्रकटितम् अस्ति। अतः भवान् बहु सम्यक् अत्र आलोचनं कृतवान् इति हेतोः व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां प्रकटयामि। अद्य अस्माभिः सह ये तावत् संयोजिताः सन्ति बहवः गवेषकाः सन्ति, बहवः मार्गदर्शकाः सन्ति। तेषु अत्र डॉक्टर सुनेली देई महोदया अस्माभिः सह संयोजिताः सन्ति गंगाधर मेहर विश्वविद्यालयतः। पुनश्च गतिकृष्ण पाणिग्राही महोदयाः झारखण्डतः संयोजिताः सन्ति। केरलतः नारायणन् नम्बूदिरी महोदयाः सन्ति। प्रोफेसर पूर्णचंद्र उपाध्याय महोदयाः ये तु अस्माकं नित्य श्रोतारः भवन्ति ते अपि अस्माभिः सह सन्ति। अत्र अस्माकं प्रसिद्धाः अलङ्कारिकाः साहित्यिकाः जुबाङ्गः विद्वांसः सोमनाथ दास महोदया अस्माभिः सह संयोजिताः सन्ति। पुनश्च अस्य कार्यक्रमस्य ये निदेशकाः उमाकान्त पण्डा महोदयाः ते अपि सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अत्र अरविन्द तिवारी महोदयाः, देवव्रत बेरा महोदयाः एते सर्वे अस्माभिः सह संयोजिताः सन्ति। अत्र सर्वेभ्यः उपस्थितेभ्यः व्यासश्री परिवारपक्षतः अहं कृतज्ञतां साधुवादं प्रकटयामि। इदानीम् अद्य अस्माकं समन्वयकाः सन्ति षडङ्गिन आचार्याः षडङ्गी महोदयाः। ते आगामिनि भानुवासरे यदि कार्यक्रमविषये काचित् सूचना अस्ति तर्हि ते सूचयन्तु, अन्यथा वयं शान्तिपाठं प्रति गमिष्यामः। आचार्यः। अस्तु, धन्यवादाः प्रशान्तकुमार महला महोदयः। अद्य तु बहु शोभनं पर्यालोचनं जातं। वस्तुतः रमाकान्त शुक्ल महोदयाः भारतस्य अमूल्य सम्पत्, तेषां वियोगे वयं सर्वे तु मर्माहताः। अद्य तु तेषां भाति मे भारतं भारतीय जनताहम् इति सर्वत्रैव गत्वा ते एतादृशं लयम् आश्रित्य गानं कुर्वन्ति स्म यत् सर्वे चकिताः। संस्कृतस्य एतादृश सरल सावलील गानं स्यात् इति वयं तावत् सर्वे दातु अन्वभवम्। अद्य तेषां उपरि महती पर्यालोचना जाता, गवेषकाः सम्प्रार्थ्यन्ते, तेषाम् उपरि बहु गवेषणं कुर्वन्तु। तत्र भारतस्य जातीयसङ्गतिः, भारतस्य विश्वभ्रातृत्वं, भारतस्य अहिंसानीति, भारतस्य राजनीतिकस्थितिः, भारतस्य भौगोलिकस्थितिः, भारतस्य सांस्कृतिकस्थितिः, इमे सर्वे विषयाः तत्र सन्ति। एकमेकं बिन्दुम् उदरीकृत्य वयं यदि गवेषणं करिष्यामः तर्हि अद्यतन पर्यालोचनं
तपस्यामेव सफलं भविष्यति। आगामिनि भानुवासरे पश्यामः। प्रायशः विवेकानन्दस्य उपरि पर्यालोचनं स्यात्। कुन्दिका बर्मन् सम्प्रार्थिता अस्ति। अन्यथा अन्यं विषयं वयं पर्यालोच्य। इदानीं तु शान्तिपाठस्य कालः। आचार्यः उमाकान्तपण्डा महोदय सम्प्रार्थने शान्तिमन्त्रम् उपस्थापयति। श्री गुरुभ्यो नमः। हरिः ओम्। स्वस्ति प्रजाभ्यो परिपालयन्तम् न्यायेन मार्गेण महिषा गोब्राह्मणेभ्यो शुभमस्तु नित्यम्। लोका समस्ता सुखिनः भवन्तु। ओम देहो शांति, अंतरिक्षं शांति, पृथ्वी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। अस्माकं रमाकान्तशुक्लमहोदयानां परमशिष्याः अस्ति अरविन्द तिवारी महोदयाः आराधन्ते। तेषामपि बहु स्वागतम्। सदा सर्वदा एव संस्कृतस्य प्रचारार्थम् आधुनिककवितानां प्रचारार्थं ते तु प्रयासरताः सन्ति। अन्येपि आचार्याः सन्ति। अस्तु, इदानीं विश्वकल्याणार्थं शान्तिमन्त्रम् उपस्थापयामः। सर्वे अन्म्यूट् कुर्वन्तु। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु निरामयाः, सर्वे सर्वेभ्यो नमो नमः। जय भारत, जय पुराणं, जय सुजाताय नवीन हायनमिदं सर्वेषां मंगलमयं भवतु।